श्रीमन्नारायणीयं दशकं 49 बृन्दावन प्रवेशः। भवत्प्रभावा विदुराहि गोपाः तरुप्रपातादिकमत्र गोष्ठे अहेतुमुत्पातगणं विशङ्क्य प्रयातुमन्यत्र मनोवितेनुः। तत्रोपनन्दाभिदगोपवर्यः जगौ भवत्प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति। बृहद्वनं तत् खलु नन्दमुख्याः विधाय गोष्ठीनमतक्षणेन त्वदन्वितत्वज्जननी निवेष्ट गरिष्ठयानानुगता विचेलुः। अनो मनोज्ञध्वनिदेनुपाली कुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायतमार्गदैर्घ्यम्। निरीक्ष्य वृन्दावनमीश नन्दत्प्रसूनकुन्द प्रमुखद्रुमौघम् अमोदताशाद्वलसान्द्रलक्ष्म्या हरिण्मणिकुट्टिमपुष्टशोभम्। नवाकनिर्गूढनिवासभेदेषु अशेषगोपेषु सुखासितेषु वनश्रियं गोपकिशोरपाली विमिश्रितपर्यगलोकतास्त्वम्। अराळमार्गागतनिर्मलापां मराळकूजाकृतनिर्मलापां निरन्तरस्मेरसरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वम्। मयूरकेकाशतलोभनीयं मयूखमालाशबलं मणीनां विरिञ्च लोकस्पृशमुच्चशृङ्गैः गिरिं च गोवर्धनमैक्षतास्त्वम्। समं ततो गोपकुमारकैस्त्वं समन्ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलामपश्यः कलिन्दजां राघवतीमिवैकाम्। तथा विदेस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् स रामोऽथ कुमारकैस्त्वं समीरगेहाधिपपाहि रोगात्। नारायण अखिलगुरो भगवान् नमस्ते।